मुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। मनोबुद्धि अहंकार चितानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च वयो भूमिर्न तेजो न वायुः चिदानन्दरूपः शिवोऽहं शिवोऽहं न च प्राणशक्यो न वै पञ्चवायु अर्णव सप्तधातुर्न वा पञ्चकोशा न वाक्पाणिपादौ न चोपस्थपायु चिदानन्दरूपः शिवोऽहं शिवोऽहं न च प्राणशक्यो न वै पञ्चवायु अर्णव सप्तधातुर्न वा पञ्चकोशः न वाक्पाणिपादौ न चोपस्थपायु चिदानन्दरूपः शिवोऽहं शिवोऽहं न मे द्वेषरागो न मे लोभमोहो मदो नैव मेनैवमार्तस्य भावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूपः शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञः अहं भोजनं नैव भोजेन भोक्ता चिदानन्दरूपः शिवोऽहं शिवोऽहं न मे मृत्युशङ्का न मे जातिभेदः पिता नैव मेनैव माता न जन्म न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपः शिवोऽहं शिवोऽहम् अहं निर्विकल्पो निराकाररूपो विभुर्व्याप् सर्वशवेन्द्रियाणां सदा मे समत्वं न मुक्तिर्न बन्धः चिदानन्दरूपः शिवोऽहं शिवोऽहम् ॐ भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गस्फुटं वांसस्तनूभिः वैशं देवहितं यदायुः स्वस्ति नः इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदः स्वस्ति नस्ताक्षरयो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पर्णो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामावित्रवयतु चोदित्री शुलुन्तानां चेतन्ति सुमतीनाम यज्ञं दधे सरस्वती महोवर्णः सरस्वती प्रचेत्यति केतुना धियो विश्वा विराजति अस्तो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्युर्मा मृतं गमय ओम शांति शांति शांति। ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ओम नारायणाय विद्महे वसुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ओम दिव्ये ब्राह्मण्ये विद्महे महाशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। ओम महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। सौराष्ट्रे सोमनाथे च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओंकारो ममलेश्वरं परल्यां वैद्यनाथे च डाकिन्यां भीमशङ्करं सेतुवन्दे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारं भूस्मेशे च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठे नरः सप्तजन्माकृतं पापं स्मरणेन विनश्यति। कौन्तेय प्रतिजानीहि न मे भक्ताः नश्यति। वसुदेवसुतं देवं कंसचाणूरमर्दनं
देवकी परमानंदम कृष्णं वंदे जगद्गुरुं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः।